പ്രാഗേവാചാര്യപുത്രാഹൃതി നിശമനയാ സ്वीयषट्सूनुवीक्ष काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्पितास्त्वं धातुशापात् हिरण्यान्वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथा पूर्वपुत्रान् मरीचे श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वम् अनुग्रहीतु कामो मिथिलां प्रापितं तापसै समेतः गच्छन् द्विमूर्तिरुभयो युगपन्निकेतम् एकेन भूरिविभवै विहितोपचार अन्येन तद्दिनभृदैश्च फलौदनाद्यै तुल्यं प्रसेदित दधात च मुक्तिमाभ्याम् भूयो तद्वरवत्यां द्विजतनयमृतिं तत्प्रलापान् अपि त्वं को वा दैवं निरुन्ध्यादिति किल कथयन् विश्ववोढाप्यसोढा जिष्णोद्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वरूढां विधातुं परमतमपद प्रेक्षणेनेति मन्ये नष्ट अष्टस्य पुत्राः पुनरपि तव तु उपेक्षया कष्टवाद स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामापपार्थ मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्य प्ररोदम् श्रुत्वा चक्रे प्रतिज्ञाम् अनुबहृदसुत सन्निवेक्ष्ये कृशानुम् मानी सत्वाम् अपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रै रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तदान्याः सुरवरनगरीर्विद्यया साध्य सद्यो मोघोद्योगपतिष्यन् हुतभुजि भवता सस्मितं वारितो भू सार्धं तेन प्रतीचीं दिशम् अतिजविनास्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रांशुं क्लिष्टदृष्टिं स्थितमदविजयं पश्येति वारां पारे त्वं प्राददर्श किमभिहितमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गादिबशयनतले दिव्यभूषायुधाध्ये आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितारम् परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम् युवां मामेव द्वौ अधिकविवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतान् इति
खलु वितीर्णान् पुनरमून् द्विजाय दायादः प्रणुत महिमा पाण्डुजनुषा एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैः अतुलविहृतिभिः प्रीणयन्नेन नेत्राः भूभारक्षेपदम्बात् पदकमलजुषां मोक्षणाय अवतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं व्यलासि प्रायेण द्वारवत्याम् आवृततयि तदा नारद त्वद्रसार्द्र तस्मान् लेभे कदाचित् खलु सुकृतनिधि त्वत्पिता तत्त्वबोधम् भक्तानाम् अग्रयायी स च खलु मतिमान् उद्धव तत्त्व एव प्राप्तो विज्ञानसारम् सखिल जनहितायाधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीतिस्नेह द्वेषानुराग प्रभृतिभिः अतुलै आश्रमै योगभेदै आर्तिं तीर्त्वा समस्ताम् अमृतपदमगु सर्वतः सर्वलोका सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूया. श्री गुरुवायूरप्पा शरणम्.